श्रीनवग्रहपीडाहरस्तोत्रम्। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः। भूमिपुत्रो महातेजा जगतां भयकृत्सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। श्रीशनिकवचम्। चतुर्भुजं शनिं देवं चापतूडीकृपाडकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमं। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुडाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः। भूमिपुत्रो महातेजा जगतां भयकृत्सदा। वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्णैश्च शतशोथसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। चतुर्भुजं शनिं देवं चापतूडीकृपाडकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमं। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः। कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु ऊरू मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फौ गुडाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। ग्रहाणामादिरादित्यो लोकरक्षणकारकः। विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः। विषमस्थानसम्भूतां पीडां हरतु मे विधुः। भूमिपुत्रो महातेजा जगतां भयकृत्सदा। वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्णैश्च शतशोथसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। चतुर्भुजं शनिं देवं चापतूडीकृपाडकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमं। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः। कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु ऊरू मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फौ गुडाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। ग्रहाणामादिरादित्यो लोकरक्षणकारकः। विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः। विषमस्थानसम्भूतां पीडां हरतु मे विधुः। भूमिपुत्रो महातेजा जगतां भयकृत्सदा। वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्णैश्च शतशोथसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। चतुर्भुजं शनिं देवं चापतूडीकृपाडकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुडाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः। भूमिपुत्रो महातेजा जगतां भयकृत्सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। चतुर्भुजं शनिं देवं चापतूडीकृपाडकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं। कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुडाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः। भूमिपुत्रो महातेजा जगतां भयकृत्सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। चतुर्भुजं शनिं देवं चापतूडीकृपाडकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुडाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्रीपद्मपुराणे शनैश्चरकवचं सम्पूर्णम्। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः। भूमिपुत्रो महातेजा जगतां भयकृत्सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्णैश्च शतशोथसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। चतुर्भुजं शनिं देवं चापतूडीकृपाडकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुडाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां। पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। ग्रहाणामादिरादित्यो लोकरक्षणकारकः। विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः। विषमस्थानसम्भूतां पीडां हरतु मे विधुः। भूमिपुत्रो महातेजा जगतां भयकृत् सदा। वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। चतुर्भुजं शनिं देवं चापतूडीकृपाडकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं। नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगृध्ररथावहं। मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं। कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं। सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमं। शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः। कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु ऊरू मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फौ गुडाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां। पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्रीपद्मपुराणे शनैश्चरकवचं सम्पूर्णम्।